ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु प्राग्दीव्यतीयप्रकरणे भवामः। प्रकरणस्य अस्य अस्माकं क्रमे तत्र प्रथमः पाठः गतपाठः प्रवृत्तः। तस्मिन् प्रथमे पाठे वयं सर्वादौ अस्य प्रकरणस्य प्रथमं सूत्रं पठितवन्तः, तस्य विकारः इति। तत्र षष्ठ्यन्तात् प्रातिपदिकात् तस्य विकारः इत्यस्मिन् अर्थे यथाविहितं प्रत्ययाः भवन्ति इति तस्य अर्थः दृष्टः। अश्मनः विकारः आश्मः इति रूपं तत्र साधितं। तत्र टिलोपविधायकं वार्तिकम् अन्यति प्रकृतिभावस्य अपवादभूतं च यद् भवति तदस्माभिः पठितं। तत्र अश्मनो विकारे टिलोपः वक्तव्यः इति तस्य वार्तिकस्य स्वरूपम् अर्थोऽपि ज्ञात एव। तदनन्तरं भस्मनः विकारः भास्मनः इति रूपं साधितं। मृत्तिकायाः विकारः मार्तिकः इति रूपान्तरं साधितं। ततश्च सूत्रं पठितम् अवयवे च प्राण्यौषधिवृक्षेभ्यः इति। नाम प्राणिवाचकाः शब्दाः, औषधिवाचकाः शब्दाः, वृक्षवाचकाश्च ये शब्दाः भवन्ति तेभ्यः तस्य अवयवः तस्य विकारः इति अर्थद्वये प्रत्ययो भवति। तत्र प्रकृतसूत्रे चकारग्रहणसामर्थ्यात् गतसूत्रात् अवयवे इत्यपि अनुवर्तते इत्यपि अस्माभिः तत्र दृष्टमेव। ततः तत्र मयूरस्य अवयवः विकारो वा मायूरः इति रूपं साधितं। मौर्वं काण्डं भस्म वा, मूर्वायाः विकारः मौर्वम् इति अपि अस्माभिः पठितं। पिप्पलस्य विकारः अवयवः वा पैप्पलम् एवं खलु, तदपि एकं रूपम् अस्माभिः पठितं। तदनन्तरं सूत्रं पठितं बिल्वादिभ्योण्। तत्र बैल्वम् इति रूपम् अस्माभिः पठितं। बिल्वस्य अवयवः विकारो वा बैल्वम् इति रूपं साधितं। तदनन्तरं कोपधाच्च इति सूत्रमपि अस्माभिः तत्र पठितं। तत्र बैल्वम् इत्यस्मात् तदेव गवेधुक् नाम बिल्वादिगणे पठिताः शब्दाः। तत्र गवेधुक् इति शब्दस्य कोपधात् इति अणिसिद्धे मयटः बाधनार्थं बिल्वादिगणे पाठः उच्यते। अन्ये च ये शब्दाः वर्तन्ते तत्र अनुदात्तादेश्च इत्यनेन ऐ न भवेत् इति एतदर्थं ते शब्दाः अनर्थं बिल्वादिगणे पठ्यन्ते इति सिद्धान्तः दृष्टः। तदुत्तरं सूत्रं कोपधाच्च इति पठितं। मूले उक्तं यत् एतेन अणप्रत्ययः भवति, ऐ इति प्रत्ययस्य अयम् अपवादो भवति इति। तत्र तर्कु इति शब्दात् तस्य अवयवः तस्य विकारः इत्यस्मिन् अर्थे तारकवम् इति रूपं साधितं। तैत्तिडिक शब्दात् तत्र तित्तिडीक इति शब्दात् तैत्तिडीकम् इति रूपं च अस्माभिः साधितं। तत्र ततः परं सूत्रं पठितं त्रपुजतनोः शुक् इति। अनेन सूत्रेण तत्र त्रपुशब्दात् जतुशब्दात् च तत्र अण इति प्रत्ययोऽपि भवति, प्रकृतेः शुगागमोऽपि भवति। तदेव तत्र मूले उक्तम्
आभ्याम् अण् स्यात् विकारे एतयोः शुगागमश्च अनयोः शुगागमोऽपि भवति त्रापुषं जातुषम् इति रूपद्वयं तत्र सिद्ध्यति। ततश्च सूत्रान्तरं पठितम् ओरैन् इति। तदेव ओरणान्तेभ्यः शब्देभ्यः ऐ इति स्यात्। तत्रापि प्राण्यौषधिवृक्षेभ्यः अवयवे विकारे इतरेभ्यस्तु विकारे भवति इति पठितम्। रूपद्वयं तत्र दैवदारवं भाद्रदारवम् इति साधितम्। क्रमशः देवदारु भद्रदारु इति आभ्यां शब्दाभ्याम् ऐ सति इदं रूपद्वयं साधितम् इति। तद्धितेषु प्राग्दीव्यतीयप्रकरणस्य प्रथमः एषः पाठः अस्माकं गतपाठः सम्पन्नः। अधुना प्राग्दीव्यतीयप्रकरणस्यास्य तत्र द्वितीयः पाठः तत्र भवति आरब्धः। अस्मिन् द्वितीये पाठे सर्वादौ तावत् वयं सूत्रम् अग्रिमं पठामः। तद्भवति एवम्: अनुदात्तादेश्च इति। तत्र अनुदात्तादेः इति एकं पदं भवति पञ्चम्यन्तं। च इति अपरं पदं भवति अव्ययपदम्। अनुदात्तः आदिः यस्य सः अनुदात्तादिः भवति, तस्य अनुदात्तादेः इति। तत्र विग्रहः ज्ञेयः, बहुव्रीहिसमासः अत्र भवति। च इति अव्ययं भवति इति अस्माभिः उक्तमेव। प्रकृतसूत्रं प्रति तत्र ओरैन् इत्यस्मात् सूत्रात् ऐन् इत्यनुवर्तते। अवयवे च प्राण्यौषधिवृक्षेभ्यः इत्यस्मात् सूत्रात् अवयवे इत्यनुवर्तते। तस्य विकारः इति सूत्रम् अनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इमानि च तत्र सूत्राणि लभ्यन्ते अधिकारवशात् अनुवर्तनवशात् वा। ततः किं कथयति व्याख्याता तत् पश्यामः। विकारे ऐति शेषः। अग्रे कथयति अवयवे च इति सूत्रमप्यत्र सम्बध्यते। तदस्माभिः अनुवृत्तिविचारवेलायां पठितमेव। ततश्च तत्र सूत्रार्थः कर्तव्यः। षष्ठ्यन्तात् अनुदात्तवर्णात् न, परन्तु अनुदात्तः आदौ भवति यस्य प्रातिपदिकस्य तादृशात् प्रातिपदिकात् नाम अनुदात्तादिप्रातिपदिकमत्र अपेक्षितं। तादृशात् प्रातिपदिकात् विकारः, तस्य विकारः तस्य अवयवः इत्यस्मिन् च अर्थे ऐ इति प्रत्ययः भवति। सम्यक्। तत्र उदाह्रियते। प्रथमम् उदाहरणं वर्तते दाधित्थं। किं मूले पश्यन्तु, दाधित्थं। द्वितीयं कापित्थं। व्याख्याता तत्र विग्रहं प्रस्तौति। ददित्थस्य अवयवः विकारो वा इति। तत्र ददित्थ इति षष्ठ्यन्तात् ददित्थः इति वृक्षविशेषः भवति। तस्मिन् फलानि फलन्ति। तर्हि तत्र
ददित्थ इति षष्ठ्यन्तात् अनुदात्तादेश्च इत्यनेन सूत्रेण ऐ भवति औत्सर्गिकम् अणं प्रबाध्य। ततः ददित्थ ऐ। ततः आदिवृद्धिः दादित्थ अ अलोपः दादित्थ दादित्थ। ततः सु अं पूर्वरूपादिकं विधाय दादित्थम् इति रूपं सिद्धं भवति। अग्रे उच्यते एवं कापित्थं। कपित्थोऽपि वृक्षविशेषः। ददित्थ कपित्थ इति समानस्य एव वर्णस्य नाम वृक्षस्य नाम भवति। व्याख्याता अग्रे कथयति एवं कापित्थं। कपित्थस्य अवयवः विकारः ऐ सति कापित्थम् इति सिद्ध्यति तदपि समानं। कोशस्य उदाहरणं ददाति अग्रे पश्यन्तु। कपित्थे तु दादित्थग्राहिमन्मथाः इत्यमरः। अमरकोशे अपि तत्र ददित्थकपित्थ इत्यनयोः शब्दयोः तत्र परिगणनं कृतं वर्तते। अतः विशेषेण अर्थज्ञानाय कोशः अत्र द्रष्टव्यः। तदेव कोशः अनन्तरम् आदौ पाणिनीयं। यतः अमरकोशविषये काचित् उक्तिः अस्ति खलु प्रसिद्धा। अमरसिंहः पापीयान् सर्वं भाष्यमचूचुरत्। समग्रात् महाभाष्यात् एव शब्दराशिः तेन सङ्कलितः तत एव चोरितः, परन्तु एकत्र क्रमेण शब्दानां सङ्कलनं विधाय लोकोपकारकं कार्यं तु कृतमेव। अग्रे अव्युत्पन्नप्रातिपदिकत्वात् फिट्स्वरेण अन्तोदात्तौ एतौ खलु। अन्तोदात्तत्वम् अनयोः फिट्स्वरेण उच्यते। तच्च फिट्सूत्रव्यवस्थायाम् अग्रे ज्ञास्यते स्वरप्रकरणे। अतः हेतौ तदेव अन्तोदात्तौ भवतः। तस्मात् अन्तोदात्तत्वं यदि सिद्धं तर्हि तस्य अन्यस्वराणाम् अनुदात्तत्वं स्वतः एव सिद्धं भवति। अतः अनुदात्तादित्वम् अनयोः शब्दयोः भवति। अन्त्यः एव अनयोः तत्र उदात्तः भवति। आदिस्तु अनुदात्तः भवति, अत एव अत्र ऐ सम्भवति इति अयं विशेषः अनुदात्तादेश्च इति सूत्रगतः भवति। ततः अग्रिमं सूत्रम् अधुना पठामः। अग्रिमं सूत्रं भवति पलाशादिभ्यो वा इति। तत्र पलाशादिभ्यः इति एकं पदं भवति। पञ्चमी विभक्तेः बहुवचनान्तं भवति। वा इति अव्ययपदं भवति। पलाशः आदिः येषां ते पलाशादयः तेभ्यः पलाशादिभ्यः एवं रीत्या अत्र विग्रहः कर्तव्यः। वा इति अव्ययपदं भवति इति वयं जानीमः। ओरञ् इत्यस्मात् ऐ इत्यनुवर्तते, अतः व्याख्याता कथयति ऐ इति शेषः नाम पलाशादिभ्यः ऐ भवति इति। अत्र अवयवे च प्राण्यौषधिवृक्षेभ्यः इत्यस्मात् अवयवे तस्य विकारः इति सूत्रं तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा ये तत्सर्वमपि अनुवर्तते। व्याख्याता कथयति अवयवे च इत्येव नाम अवयवार्थे अपि भवति। तर्हि अर्थः कः सूत्रस्य आहत्य पलाशादिगणे पठितेभ्यः शब्देभ्यः तस्य विकारः तस्य अवयवः इत्यस्मिन् अर्थे षष्ठ्यन्तेभ्यः ते पलाशादिगणशब्दाः षष्ठ्यन्ताः एव ग्राह्याः।
विकल्पेन ऐम् इति प्रत्ययो भवति, तस्य विकारः तस्य अवयवः इति अर्थद्वये क्रमशः। तत्र उदाह्रियते पालाशं खादिरम्। अपि च पलाशादिगणे के शब्दाः पठिताः तान् शब्दान् अपि सकृत् पश्यामः। पलाश, खदिर, शिंशप, स्यन्दन, पुलाक, करीर, शिरीष, यवास, विकङ्कत एते शब्दाः पलाशादिगणे पठिताः वर्तन्ते। तर्हि तत्र पलाशस्य अवयवः विकारो वा पलाशः वृक्षविशेषः, तत् किं भवति? पालाशम् इति भवति। ऐं सति आदिवृद्धिः अलोपादिकं भवन्तः जानन्त्येव। खादिरं, खदिरः, खदिरोऽपि वृक्षविशेषः, खदिरस्य विकारः अवयवो वा खादिरम् इति रूपं तत्र सिद्धं भवति। एवं खलु? एवम् अन्येपि शब्दाः तत्र वर्तन्ते। आम्, तृतीयमपि उदाहरणं मूले दत्तं, कारीरम्। करीरस्य विकारः अवयवो वा? अयमपि वृक्षविशेषः वा अथवा अर्थान्तरमस्य इति करीरशब्दस्य तदर्थं कोशः सद्यः द्रष्टव्यः। एवं खलु? करीरस्य प्रायशः वृक्षविशेषः एव स्यात्, तथापि सकृत् जिज्ञासा उत्पन्ना इति कृत्वा करीरः वंशाङ्कुरः इत्यारः, वंशवृक्षस्य अङ्कुरः इत्युच्यते। अपि च घटः इत्यस्य घट इत्यपि अर्थः भवति। वंशवृक्षः भवति खलु, बेम्बु इति आङ्ग्लभाषायाम् उच्यते, तस्य विकारः अपि तस्य अङ्कुरः अपि कारीरम् इत्युच्यते। तस्य अवयवः विकारो वा कारीरम् इति वक्तुं शक्यते। अन्येपि शब्दाः सन्ति पलाशादिगणे, येभ्यः शब्देभ्यः वयं यथायथम् अयं प्रत्ययं विधाय तेषां रूपाणां निर्माणं कर्तुं शक्नुमः। व्याख्याता किमस्ति कथयन् तद् एकवारं पश्यामः। सः कथयति यत् पलाशखदिरशिंशप स्यन्दनानां नाम एते शब्दाः केचन। पलाशखदिरशिंशप स्यन्दन एते गणे पठिताः सन्ति खलु शब्दाः क्रमशः। नाम येषाम् अनुदात्तादित्वात् नित्यं प्राप्ते, अनुदात्तादेश्च एतेन सूत्रेण नित्यं प्राप्नोति स्म। कः? ऐं। इतरेषाम् अप्राप्ते विकल्पोऽयं, नाम उभयत्र विभाषा अस्ति एषा। का? पलाशादिभ्यो वा इति प्राप्ता प्राप्तविभाषा, अर्थात् उभयत्र विभाषा एषा वर्तते। अयम् एतावान् विशेषः पलाशादिभ्यो वा इति सूत्रगतः भवति। तदधुना अग्रिमं सूत्रमारभ्यते। अग्रिमं सूत्रं वर्तते एवं, शम्या श्लैं। तत्र शम्याः इति शमी इति शब्दस्य पञ्चमी विभक्तेः एकवचनान्तं रूपं भवति। श्लैं इति प्रथमा विभक्तेः एकवचनान्तं रूपं भवति। प्रकृते अवयवे च प्राण्यौषधिवृक्षेभ्यः इत्यस्मात् सूत्रात् अवयवे इत्यनुवर्तते। तस्य विकारः तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा ये तत्सर्वम् अपि अत्र अनुवर्तते। ततः सूत्रार्थः कर्तव्यः। तत्र च किं कथयन्नस्ति व्याख्याता?
तत् पश्यामः। कथयति शमीशब्दः गौरादिङीषन्तः, गौरादिगणपठितः, अतः ङीषन्तः, षिद्गौरादिभ्यश्च इत्यनेन ङीषन्तः वर्तते। एवं खलु। कथयति सूत्रार्थं ततः कथयति। किं कथयति चेत् तस्मात्, तस्मात् कस्मात्, शमी इति शब्दात्, षष्ठ्यन्तात्, अवयवे विकारे च श्लञ् स्यादित्यर्थः। नाम श्लञ् इति प्रत्ययो भवति इति अर्थः। कथयति षकारलकाराविदौ, नाम श्लञ् षकारः यः अस्ति तस्य षफ् प्रत्ययस्य इत्यनेन इतसंज्ञा, लकारश्च यः वर्तते तस्य हलन्त्यम् इत्यनेन इतसंज्ञा। किमवशिष्यते? ला इत्येव खलु अवशिष्यते, अन्यत् तु सर्वं लुप्तं भवति तत्र। कथयति अनुदात्तादेश्च इत्ययोपवादः, नाम अनुदात्तादेश्च इत्यनेन प्रकृते अयि प्राप्तः भवति, परन्तु तमयं प्रबाध्य प्रकृते श्लञ् विधीयते। अतः शमी श्लञ्, शमी ल, अग्रे उदाह्रियते शामिलं भस्म इति। मूले पश्यन्तु, शामिलं भस्म। तर्हि शम्याः विकारः इत्यस्मिन् अर्थे शमी इत्यस्मात् श्लञ् आदिवृद्धिः, श्लञ्ञित् अतः केन? तद्धिते श्वचामादेः इत्यनेन। शामी ला, एवं खलु। प्रकृते मकारोत्तरवर्ती यः ईकारः वर्तते तस्य लोपाय निमित्तं नास्ति। नाम तस्य लोपः तदा एव भवितुम् अर्हति स्म यदि तस्य भसंज्ञा स्यात्। यस्य इति च इत्यस्य कृते भसंज्ञकस्य अपेक्षा भवति। तस्य भसंज्ञा एव नास्ति इति कृत्वा सः ईकारः न लुप्यते, सः तथैव तिष्ठति। अतः कुतः भसंज्ञा कुतः न सम्भवा? यतः अग्रे अकारादिः प्रत्ययः नास्ति, अजादिः प्रत्ययोऽपि नास्ति। एवं खलु। अतः इत्येवं शामिलं भस्म इति रूपं सिद्ध्यति। शमी इत्यपि कश्चन वृक्षविशेष एव। कथयति अग्रे शम्याः विकारः इत्यर्थः। ततः स्त्रियाम् उदाहरति, नाम श्लञ् षिदनुबन्धः खलु स्थापितः, तस्य अनुबन्धस्य प्रयोजनं दर्शयति। किं? मूले तत्र कथयति किं? षित्वा ङीष् केन? षिद्गौरादिभ्यश्च इत्यनेन तत्र उच्यते शामिली सृकु इति उदाह्रियते खलु। सृक् इति यः शब्दः सः स्त्रीलिङ्गे भवति। एवं खलु। एकः भवति स्रक्, सः न, सृक् एषः यज्ञपात्रविशेषः इत्युच्यते। येन यस्मिन् तत्र घृतं पूरयित्वा ततः घृताहुतयः समर्प्यन्ते अग्नौ, सा सृक् इत्युच्यते। एवं खलु। तर्हि तत्र शामिली सृक्, तत्र शमी इत्यस्मात् तदेव शामिल एतावत्, नाम श्लयं कृत्वा शामिल इति शब्दः तु सिद्धः भवति पूर्वदेव। ततः शामिल इत्यस्मात् स्त्रीत्वविवक्षायां ङीष् भवति। शामिल ई, लकारोत्तरवर्तिनः अकारस्य लोपः,
शामिल् इ शामिली इति ततः सुप्रत्ययः हल्ङ्यादनसोर्लोपे सति शामिली इति रूपं सिद्धं भवति। अग्रे कथयति शम्याः विकारः इत्यर्थः। तदस्माभिः पठितमेव। अग्रे कथयति वरुणप्रघासेषु शमीमय्यः सृचः प्रसिद्धाः इति। वर्णप्रघासेषु नाम वर्ण यज्ञविशेषेषु शमीमय्यः नाम शम्या निर्मिताः अथवा शमिकाष्ठयुक्ताः सृचः नाम यज्ञपात्रविशेषाः प्रसिद्धाः भवन्ति। कथयति अवयवे तु शामिली शाखा इति। शमी इति वृक्षः वर्तते, तस्य वृक्षस्य शाखा या वर्तते सा शामिली इत्युच्यते। कुतः? तस्य शमी इत्याख्यस्य वृक्षस्य अवयवः अस्ति का सा शाखा इति। एतावान् विशेषः शम्याश्लैन् इति सूत्रगतः भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रिमं सूत्रं भवति मयड्वैतयोर्भाषायामभक्ष्याच्छादनयोः इति। सूत्रे मयड्वैतयोः नैव प्रथमं पदमस्ति सूत्रे मयट् इति। तद् प्रथमान्तं भवति, विधीयमानं प्रथमान्तं, प्रथमाविभक्तेः एकवचनान्तं भवति। वा इति द्वितीयं पदम् अस्ति, तद् अव्ययपदं भवति। एतयोः इति एतत् शब्दस्य तत्र सप्तमी विभक्तेः द्विवचनान्तं रूपं भवति। तदनन्तरं तृतीयं पदं भवति सूत्रे भाषायां। भाषा इति शब्दस्य सप्तमी विभक्तेः एकवचनान्तं तद्रूपं भवति भाषायां। ततः चतुर्थं पदं भवति। प्रथमं पदं मयट्, द्वितीयं पदं वा, तृतीयं पदम् एतयोः, चतुर्थं पदं भाषायां, पञ्चमं पदम् पञ्चमम् अस्ति अन्तिमं पदम् अभक्ष्याच्छादनयोः इति पञ्चमं वर्तते। तत्र अभक्ष्याच्छादनयोः इत्यस्य विग्रहः ज्ञेयः। भक्ष्यञ्च आच्छादनञ्च। भक्ष्याच्छादने तयोः भक्ष्याच्छादनयोः इत्यस्ति। तत्र अपि सप्तमी विभक्तेः द्विवचनमेव वर्तते। प्रकृतसूत्रं प्रति तत्र अवयवे च प्राण्यौषधिवृक्षेभ्यः इत्यस्मात् सूत्रात् अवयवे तस्य विकारः तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमात् वा एतत् सर्वमपि लभ्यते। अमीषा अनुवर्तनं भवति। ततः सूत्रार्थः कर्तव्यः। तत्र मूले पश्यन्तु, प्रकृतिमात्रात् मयट् वा स्यात्। विकारावयवयोः
नाम विकारार्थे तस्य विकारः तस्य अवयवः इत्यस्मिन् अर्थे इति। तत्र प्रकृतिमात्रात् इति अर्थः कुतः लब्धः इत्यत्र व्याख्याता किञ्चित् कथयन् अस्ति। अतः मयिड् वैतयोः इत्यतः अनन्तरं पश्यामः किं कथयति पश्यन्तु। अधिकारादेव विकारावयवयोः इति सिद्धेः, एवं खलु? विकारार्थोऽपि आयाति, अवयवार्थः अपि आगच्छति। कुतः? तयोः सूत्रयोः अत्र अधिकारः वर्तते। एतयोः इति वचनं नाम सूत्रे एतयोः इति यदुक्तम् उक्तवक्ष्यमाणापवादविषयेष्वपि, नाम उक्ताः ये अपवादाः, वक्ष्यन्ते च ये अपवादाः, तेषां अपवादानां विषये अपि पक्षे मयडर्थं, नाम पक्षे मयड् भवतु एतदर्थम् एतयोः इति पदस्य ग्रहणं कृतम् इति भाष्ये स्पष्टम्। नाम इति भाष्ये एषः सिद्धान्तः तत्र उक्तः वर्तते। तेन किं? तेन बिल्वमयं बैल्वम् इत्यादि सिद्ध्यति इति अभिप्रेत्याह। पूर्वं बिल्वादिभ्यश्च इति सूत्रं खलु पठितं? नैव, बिल्वादिभ्योण इति खलु पठितं। बैल्वम् इति रूपं खलु तत्र साधितं। तर्हि तत्र बैल्वम् इति एकमेव न, बैल्वमयं नाम बिल्वस्य अवयवः अथवा बिल्वस्य विकारः इत्यस्मिन् अर्थे अपि मयड् भवति इति प्रकृते एतयोः इत्यस्य ग्रहणेन एतावान् सिद्धान्तः अत्र प्रतिपाद्यते इति भावः। इति अभिप्रेत्याह, नाम एतावत् सर्वं मनसि कृत्य कथयति। किं तत्र अग्रे उच्यते? प्रकृतिमात्रात् इति, एवं खलु? सूत्रार्थं पश्यन्तु। प्रकृतिमात्रात् मयड् वा स्यात् इति। विकारावयवयोः तत्र उच्यते। प्रकृतिमात्रात् इत्यस्य अर्थं कथयति व्याख्याता। सर्वस्याः प्रकृतेः, नाम सर्वस्याः अपि प्रकृतेः एषा व्यवस्था तत्र ज्ञातव्या। तदेव प्रकृतिमात्रात् मूले उक्तं प्रकृतिमात्रात् मयड् वा स्यात् विकारावयवयोः। नाम तर्हि तदेव पूर्वं यः विषयः उक्तः, उक्तः विषयः, उक्तः अपवादः तदेव उपरि पङ्क्तिः अस्ति खलु, उक्तवक्ष्यमाणापवादविषयेष्वपि। नाम उक्तः यः अपवादः, अग्रे च यः अपवादः, तत्र सः अपवादप्रत्ययः एव न, परन्तु तत्र अयं मयडपि भविष्यति इति एतदर्थम् एतयोः ग्रहणं कृतं वर्तते। अतः च अयं सूत्रार्थः अत्र लभ्यते। अपि च कश्चन निषेधः अपि तत्र वर्तते, अभक्ष्याच्छादनयोः, अर्थात् षष्ठ्यन्तात् प्रातिपदिकात्, नाम प्रकृतिमात्रात् इत्यर्थः, तस्य विकारः तस्य अवयवः इत्यस्मिन् अर्थे विकल्पेन मयड् भवति सत्यं, परन्तु विकारः अवयवः च यः वर्तते सः भक्ष्यः न स्यात्, आच्छादनं च न स्यात्। अपि च भाषायामेव तदपि स्मर्तव्यं। भाषायां नाम लौकिकप्रयोगविषये एव एषा व्यवस्था, न तु वैदिकप्रयोगविषये एषा व्यवस्था अस्ति। तत्सर्वमपि सूत्रे युगपत् ये विषयाः, याः आवश्यकताः उक्ताः वर्तन्ते, ताः सर्वाः अपि बुद्धौ संस्थाप्य अग्रे प्रवर्तितव्यम्। अग्रे उदाह्रियते तत्र अश्ममयम् आश्मनम्। आश्मनम् इति पूर्वं साधितं खलु।
परन्तु तत्र अश्मनः विकारः आश्मः, अश्मनो विकारे टिलोपः इत्युक्तं किल। तर्हि अत्र कथम् आश्मनम् इति तद् द्रक्ष्यामः। कथयति मयटि अन्तर्वर्तिनीं विभक्तिमाश्रित्य पदत्वं न लोपः, एवं खलु। तदेव अश्मनः विकारः इति अस्मिन् अर्थे तत्र अश्मन् इति शब्दात् मयट् इति प्रत्ययः, एवं खलु। तर्हि मयटि सति तत्र अश्ममयं नाम अश्मन् इत्यत्र यः नकारः वर्तते तस्य लोपः खलु कर्तव्यः। अतः तदेव उक्तं मयटि नाम मयट् प्रत्ययः यदा परतः भवति तदा अन्तर्वर्तिनीं विभक्तिम् आश्रित्य। अन्तर्वर्तिनी विभक्तिः का? षष्ठी। अश्मन्ङस् मयट् सुबन्तादेव खलु तद्धितोत्पत्तिः इति वयं जानीमः। अतः अश्मन्मयट् नकारलोपे अश्ममय न लोपः प्रातिपदिकान्तस्य इत्यस्मै सूत्राय नकारान्तः शब्दः तादृशः अपेक्षितः भवति यस्य प्रातिपदिकसंज्ञा अपि भवति पदसंज्ञा अपि भवति इति शब्दाधिकारप्रकरणादारभ्य वयं पठन्तः स्मः, एवं किल। ततः मयट् नाम पक्षे विकल्पेन खलु मयट् भवति, पक्षे तत्र प्रत्ययान्तरं भवति, आश्मनम् इत्युच्यते। तत्र आश्मनम् इति साध्यते। किं कथयति पश्यन्तु। कल्माषाङ्घ्रि नाम कश्चिद् राजा। किं नाम तस्य? कल्माषाङ्घ्रिः। तत्पत्न्यां वसिष्ठेन उत्पादितः अश्मकः इति। अश्मन् शब्दात् स्वार्थे कप् प्रत्ययः नाम अश्मकशब्दः साध्यते। कथं सिद्ध्यति इति उक्तमेव खलु। नाम कल्माषाङ्घ्रेः पत्नी काचिदासीत्, तस्यां वसिष्ठेन उत्पादितः, नियोगद्वारा वा अथवा कथं वा तदर्थम् ऐतिह्यम् अत्र द्रष्टव्यं भवतु। तर्हि अश्मक इति रूपं सिद्ध्यति। कुतः? अश्मन् शब्दात् स्वार्थे कप् प्रत्ययः भवति। कथयति तदभावे अश्म इत्यपि नाम। स्वार्थे कप् प्रत्ययः यदा न क्रियते तदा अश्मा इत्यपि नाम भवति तस्य। यः वसिष्ठेन कल्माषाङ्घ्रि राज्ञः कल्माषाङ्घ्रेः राज्ञः पत्न्यां यः उत्पादितः, तदभावे अश्मा इत्यपि नाम भवति इत्युक्तम्। नाम यस्मिन् पक्षे स्वार्थे कप् प्रत्ययो न भवति तदा अश्मा इत्यपि भवति। तस्य विकारः अवयवः वा इत्यस्मिन् अर्थे कथयति अन्यति प्रकृतिभावान् न टिलोपः। नाम तस्य विकारः अवयवः वा कः भवति? आश्मनः। अश्मनः विकारः अवयवः वा आश्मनः। आश्मन् शब्दात् तत्र पक्षे तत्र तस्य विकारः इत्यस्मिन् अर्थे औत्सर्गिकः अण् अपि भविष्यति, एवं किल। अतः अश्मन् अण् आदिवृद्धिः आश्मन् आश्मना स्वस्य सस्य ऋत्विसर्गति आश्मनः इति रूपं सिद्धं भवति, एवं खलु। अत्र शङ्क्यते, तदेव या शङ्का अस्माभिः पूर्वं कृता आसीत्। अश्मनो विकारे टिलोपः वाच्यः इति वार्तिकेन टिलोपः कुतो न? तत्र कथयति व्याख्याता। न च विकारार्थकत्वे अश्मनो विकारे इति टिलोपः शङ्क्यः। तत्र
पाषाणवाचकत्वेन प्रसिद्धस्य अश्मन् शब्दस्यैव ग्रहणादिति भावः इति। नाम तत्र पाषाणवाचकत्वेन प्रसिद्धस्य अश्मन् शब्दस्य एव तत्र ग्रहणं क्रियते, मनुष्यवाचकस्य तु ग्रहणं तत्र न क्रियते इति। सिद्धान्तः भाष्यादिषु अस्ति वा इति तु द्रष्टव्यं, परन्तु एवं सिद्धान्तकथने भाष्यस्य उद्धरणं तु न दत्तवान्, परन्तु द्रष्टव्यं सद्यः। नाम यत्र पाषाणविषयः नास्ति, तस्य विकारः तस्य अवयवः इत्यस्मिन् विषये तत्र टिलोपः न प्रवर्तते, तत्र टिलोपाभावः एव भवति, अर्थात् टिभागः तथैव तिष्ठति इत्यर्थः। अतः आश्मनः इत्येव तत्र रूपं भवति इति। एवं किल। एवञ्च अश्ममयम् आश्मनम् इति रूपद्वयम् अस्माभिः अत्र साधितम्। अग्रे कथयति अभक्ष इत्यादि किम् अभक्ष्याच्छादनयोः इति खलु उच्यते। तत्र पृच्छति तत् कुतः चेत् मौद्गस्सूपः इति। तत्र मुद्गस्य विकारः एवं किल, सूपः सः मौद्गः एव भवति, मुद्गमयः न भवति। कुतः भक्ष्यपदार्थः सः, भक्ष्यस्य तु निषेधः कृतः वर्तते सूत्रे, अभक्ष्याच्छादनयोः इति वचनेन। एवमेव कार्पासम् आच्छादनम् इति, एवं खलु। तत्र कार्पास इति शब्दात् मैट् न भवति। कुतः? यतः यः विकारभूतः अथवा अवयवभूतः तद् आच्छादनं वर्तते, येन आच्छाद्यते, तादृशः अपि नापेक्षितः। अतः मैट् अत्र न भवति, अपि तु औत्सर्गिकः अण एव अत्र मुद्गशब्दात् कार्पासशब्दाच्च भवति। मौद्गः कार्पासम् इति रूपम् एव भवति इति। किञ्च भाषायामेव इदं भवति इत्यपि स्मर्तव्यं। वैदिकी तु व्यवस्था एषा न, लौकिकी एषा व्यवस्था भवति इत्यपि अस्माभिः स्मर्तव्यम्। समीचीनम्। ततः अग्रिमं सूत्रम् अत्र अस्माभिः पठनीयं वर्तते। सूत्रम् अग्रिमं भवति नित्यं वृद्धशरादिभ्यः इति। सूत्रे नित्यम् इति एकं पदं भवति, वृद्धशरादिभ्यः इति द्वितीयं पदं भवति। तत्र नित्यम् इति प्रथमान्तं पदं भवति, नपुंसकलिङ्गे भवति, वयं जानीमः। ततश्च द्वितीयं पदं भवति, तत्र तस्य एवं विग्रहः कर्तव्यः। वृद्धश्च शरादयश्च, सत्यं नैव, वृद्धाश्च शरादयश्च, एवं बहुवचनत्वेनैव विग्रहः कर्तव्यः। वृद्धशरादयः, तेभ्यः वृद्धशरादिभ्यः पञ्चम्यन्तम् इदं भवति। शर आदिः येषां ते शरादयः, एवं शरादिशब्दस्यापि विग्रहः अत्र कर्तव्यः। तत्र शरादिः कश्चन गणः, तस्मिन् केचन शब्दाः पठिताः, ते एवं शर, दर्भ, मृद्, मृत्, कुटी, तृण, सोम, बल्वज, एते केचन तत्र शब्दाः पठिताः वर्तन्ते। समीचीनम्।
सूत्रार्थः। तादृशानि प्रातिपदिकानि षष्ठ्यन्तानि यानि वृद्धसंज्ञकानि भवन्ति। वृद्धसंज्ञा च केषां भवति इति वयं जानीमः एव। सम्यक्। ततः तादृशानि च शब्दस्वरूपाणि अथवा प्रातिपदिकानि षष्ठ्यन्तानि यानि शरादिगणे पठितानि भवन्ति तेभ्यः च प्रातिपदिकेभ्यः। तत्र नित्यं मयट् भवति। कुतः? यतः प्रकृते मयड् वैतयोर्भाषायां भक्ष्याच्छादनयोः इत्यस्मात् सूत्रात् मयट् इत्यस्य अनुवर्तनं भवति। तस्य विकारः इति तु अनुवर्तते एव। ततः तद्धिताः प्रत्ययः परश्च समर्थानां प्रथमाद्वा इति एतदपि सर्वम् अत्र अनुवर्तते। सम्यक्। तर्हि तदेव वृद्धसंज्ञकेभ्यः शब्देभ्यः शरादिगणे पठितेभ्यः शब्देभ्यः च नित्यतया मयट् प्रत्ययः भवति। तस्य अवयवः तस्य विकारः इत्यस्मिन् च अर्थे इति सूत्रस्य अर्थः। समीचीनम्। तत्र उदाहरति व्याख्याता किं कथयति तत् पश्यामः। नित्यमिति योगविभागलब्धमिदं न ततः पूर्वं कथयति मयड् इति शेषः। नाम मयट् इति प्रत्ययः अत्र शेषो भवति। नाम इति सूत्रार्थः अत्र नाम एतेभ्यः मयट् भवति इति शेषः इति सूत्रार्थे शेषः योजनीयः इत्यर्थः। उक्तविकल्पस्यापवादः नाम मयड् वैतयोर्भाषायाम् इत्यादिना सूत्रेण यः विकल्पः उक्तः तस्य अयम् अपवादः नाम नित्यतया भवति इत्यर्थः। उदाह्रियते मूले पश्यन्तु। आम्रमयं शरमयं वृद्धसंज्ञकस्य उदाहरणं दीयते। आम्रमयम् आम्रशब्दः वृद्धसंज्ञकः खलु। कुतः? वृद्धिर्यस्याजामादिस्तद्वृद्धम् इत्यनेन। तदनन्तरं शरमयं तत्र शरादिगणे पठितात् शब्दात् मयटः उदाहरणं तस्य विकारः तस्य अवयवः इत्यस्मिन् अर्थे शरमयम् इति। शरशब्दस्य अनेकः अर्थः अस्ति। कोशः द्रष्टव्यः। अस्तु। अत्र वार्तिकं तत् किम् इति चेत् एकाचो नित्यम् इति। एकाचोपि नित्यं भवति। कः नित्यतया भवति? कः? मयट् इत्यर्थः। कथयति नित्यमिति योगविभागलब्धमिदम् इति। नित्यं वृद्धशरादिभ्यः इत्यत्र नित्यम् इति योगविभागः क्रियते। ततः एवम् अर्थः सिद्ध्यति यः वार्तिकेन उच्यमानः वर्तते इति ग्रन्थकारः। भाष्ये एवमेव सिद्धान्तः उक्तः इति तु द्रष्टव्यम्। उक्तः स्यादेव अतः एव व्याख्याता कथयन्नस्ति। तथापि अधिकजिज्ञासायै तत्र भाष्यं द्रष्टव्यम्। उदाहरति किं? त्वङ्मयं वाङ्मयम् एवं खलु। त्वङ्मयम् इत्यत्र त्वच् इति मूलशब्दः भवति। सः च एकाच्। तस्मिन् एक एव अच् वर्तते। वकार उत्तरवर्ती अकारः यः वर्तते स एव वाङ्मयम् इत्यत्रापि एकः एव अच् वर्तते। वकारोत्तरवर्ती आकारः। अतः तस्मात् तत्र मयट् नित्यतया भवति इति। तदेव त्वङ्मयम् इत्यादि इत्यत्र त्वच् मयम् इति भवति। वाङ्मयम् इत्यत्र वाचमयम् इति भवति। सन्धिकार्यम् उभयत्र समानं वर्तते। झलाञ्जषोन्ति इत्यनेन आदौ तत्र न ततः अपि पूर्वं चोह्कु इत्यनेन
चकारस्य कुत्वं भवति आदौ। एवं खलु? कुत्वात् तत्र ककारः लब्धः भवति। एवं खलु? वाक् मयं त्वक् मयं वाक् मयं तदनन्तरं झलाञ्जषोन्देत्यनेन ककारस्य गकारः भवति। त्वग् मयं वाग् मयं तदनन्तरं प्रत्यये भाषायां नित्यमित्यनेन नित्यतया तत्र अनुनासिकत्वं भवति। गकारस्य ङकारः आगच्छति। अतः तत्र त्वं मयं वाङ् मयम् इति तत्र रूपं सिद्धं भवति। एवं खलु? अग्रे किमुच्यते तद्द्रष्टव्यम्। मूले कथयति कथं तर्हि आप्यम् अम्मयम् इति। आप्यम् अपां विकारः आप्यम् अम्मयम् अपां विकारः अम्मयम्। यत् उभयत्रापि मूलशब्दः कः? अपु। जलार्थे अपशब्दः नित्यबहुवचनान्ते वचनान्तः उपयुज्यते अपु इति बकारान्तः। तर्हि पृच्छति तर्हि उभयथापि प्रयोगः श्रूयते खलु? आप्यं नाम अपां विकारः आप्यम् अथवा तत्र विकारः इति अर्थः अस्ति वा न वा इति चिन्तयिष्यते। परन्तु आप्यम् आम्मयम् आप्यम् अम्मयम् इति उभयथापि रूपं कथम्? एवं किल तत्र कथयति आप्यम् इति तु भिन्नप्रत्ययः ष्यङ् इति वक्ष्यते। तत्र अम्मयम् इत्यत्र मयट् वर्तते। एवं खलु? तर्हि मयट् पक्षे ष्यङ् इति कथं? तत्र तयोः सिद्धिः उच्यमाना वर्तते। कथयति व्याख्याता अपामिदम् आपं तस्येदम् इति अण। एवं खलु? अपाम् इदम् अपां नाम जलम् इत्यर्थः। नित्यबहुवचनान्तः सः शब्दः। अपामिदम् आपम् अपशब्दात् अणप्रत्ययः आपम् इत्युच्यते। ततः कथयति ततः स्वार्थे चतुर्वर्णादित्वात् ष्यञ् आप्यमिति रूपमित्यर्थः। एवं खलु? सूत्रमग्रे पठिष्यते। तत्र चातुर्वर्ण्यादीनां स्वार्थे उपसङ्ख्यानं तत्र पञ्चमाध्याये गुणवचनब्राह्मणादिभ्यः कर्मणि च इत्यनेन ष्यञ् इति प्रत्ययः विधीयते। एवं किल? सः च ष्यञ् तत्र एकेन वार्तिकेनापि विधीयते। चातुर्वर्ण्यादीनां स्वार्थे उपसङ्ख्यानं नाम चातुर्वर्ण्यादिगणे ये शब्दाः पठिताः तेभ्यः स्वार्थे ष्यञः उपसङ्ख्यानं कर्तव्यमिति। तत्र आपशब्दः अपि पठनीयः। अतः अस्मात् स्वार्थे आप्यं नाम स्वार्थे ष्यञ् सति आप्यम् इति रूपमपि साधनीयम् इत्यर्थः। एवं खलु? तत्रैव पक्षे मयट् यत्र भवति तत्र तु मयट् तु तत्र भवत्येव। एवं खलु? अम्मयम् इति। एवं किल? अम्मयम् इति अपां विकारः इत्यस्मिन् अर्थे तु एतेनैव सेत्स्यति केन? एकाचो नित्यं तेन नित्यतया भविष्यति। परन्तु आप्यम् इति रूपमपि यदि साधनीयं तत्र अर्थान्तरम् आश्रयणीयम् इत्यर्थः। साक्षात् तस्य विकारः अथवा तत्र तस्य अवयवः इति अर्थम् अस्वीकृत्य अपामिदम् आपमिति आदौ साधनीयं। ततः अत्र तत्रैव तदेव वार्तिकं चातुर्वर्ण्यादीनां स्वार्थे उपसङ्ख्यानम् इत्यनेन आप इति अण्णन्तात् ष्यञ् विधेयः इति तदेव च मूले कथयन्नस्ति। पश्यन्तु इति तस्येदम्
इत्यण्णन्तात् स्वार्थे श्यञ् इति। अण्णन्तात् प्रकृते स्वार्थिकः श्यञ् प्रत्ययः विधीयते यदि तर्हि आप्यम् इत्यपि रूपं सिद्ध्यति। किञ्चित् तत्र विकारार्थस्य अथवा अवयवार्थस्य पोषकः अर्थः अथवा तद्वदेव अर्थः यः भिन्नः अर्थः तस्येदम् इत्यर्थः अत्र स्वीकर्तव्यः। तस्मात् स्वार्थिकः श्यञ् विधेयः तदा आप्यम् इत्यपि रूपं साधयितुं शक्यते। अतः एकाचो नित्यम् इति वार्तिकं दृष्ट्वा अम्मयम् इत्येकमेव रूपं भवति इति तु तत्र न शङ्कनीयम् इति भावः। समीचीनम् इति वर्तते अस्मिन् सूत्रे कश्चन विशेषः। ततः अग्रिमं सूत्रम् अधुना प्रविशामः। अग्रिमं सूत्रं वर्तते गोश्च पुरीषे इति। सूत्रे तत्र द्वे पदे पदत्रयं वर्तते। गोः पञ्चम्यन्तं, गोशब्दस्य ओकारान्तस्य पञ्चमी विभक्तेः एकवचनान्तं भवति। च इति अव्ययपदं, पुरीषे इति सप्तम्यन्तं पदं, सप्तमी विभक्तेः एकवचनान्तं तत्पदं भवति। त्रीणि पदानि अस्मिन् सूत्रे भवन्ति। ततः तस्य विकारः इति अनुवर्तते। मैडवैतयोर्भाषायाम् अभक्ष्याच्छादनम् इत्यस्मात् सूत्रात् मयट् इत्यनुवर्तते। तद्धिताः प्रत्ययः परश्च समर्थानां प्रथमाद्वा इति च अत्र सर्वम् अनुवर्तते। ततः सूत्रार्थः कर्तव्यः। मूले साक्षात् उदाहरणमेव उक्तं। व्याख्याता कथयति नित्यं मयडित्यनुवर्तते। नित्यं वृद्धशरादिभ्यः नित्यम् इति अनुवर्तते। मयड् वैतयोः इत्यतः मयड् इत्यनुवर्तते इति कथयति। तत्र पुरीषार्थः यदि गम्यमानः भवति, पुरीषं नाम मलं, तदा गोशब्दात् तस्य विकारः इत्याद्यर्थे, तस्य विकारः इत्येव, अवयवः तु न भवति, तस्य विकारः इत्यस्मिन् अर्थे तत्र मयट् प्रत्ययः वक्तव्यः इत्यर्थः। सम्यक् उदाह्रियते। गोमयं कः विग्रहः? गोः विकारः नैव, गोः पुरीषं, यतः गो क्षन्तव्यः, गोः पुरीषे इति खलु उक्तम्। अतः गो इति षष्ठ्यन्तात् तत्र मयट् प्रत्ययः विकारार्थकः। प्रकृते च सः विकारः पुरीषरूपः। अतः गो मय सुप्रत्ययः अं तस्य स्थाने भवति। ततः पूर्वरूपादिकं विधाय गोमयम् इति रूपं तत्र सिद्धं भवति। एवं किल। व्याख्याता तत्र कथयति किञ्चित्। यद्यपि पुरीषं न गोर्विकारः नाप्यवयवः, एवं खलु। पुरीषं यद्वर्तते गोः विकारः अपि नास्ति, न अवयवोऽपि नास्ति इत्युच्यते। अग्रे कथयति तथापि तस्येदमित्यर्थे अयं प्रत्ययः इति कथयति। परन्तु वस्तुतः गोः विकारः सत्यं, गोः विकारः न भवति। सः किं पुरीषं गौः यत् खादति तृणादिकं तद्विकाररूपेण लब्धं भवति। सत्यमेव उक्तवान् एषः। एवं खलु। तथापि कथयति तथापि तस्येदमित्यर्थे अयं प्रत्ययः इति प्रतिपादयति। एवं खलु। सम्बन्धत्वात् तस्येदम् इति षष्ठ्या निर्वाहः कर्तुं शक्यते इति व्याख्याता कथयन् अस्ति। तत्त्वबोधिनी किमपि कथयति वा? कथयति पुरीषं न विकारो नाप्यवयवः
तथापि तस्येदमित्यर्थे अयं प्रत्ययः विकारावयवयोस्तु गोपयसोर्यत् वक्ष्यति। पुरीषे किं गव्यं पयः एवं नाम विकारावयवयोस्तु गोपयसोर्यत् यत् प्रत्ययः अग्रे वक्ष्यते। प्रकृतिविकारः न प्रकृति तस्येदमित्यस्मिन्नेव अर्थे अत्र अयं प्रत्ययः ज्ञेयः इति काञ्चित् स्पष्टताम् अकार्षीत् ग्रन्थकारः। सम्यक् अद्य तावत् एतावानेव पाठः प्रवृत्तः। इतः अग्रे वयम् अग्रिमपाठे पठिष्यामः। अत्रैव मङ्गलं क्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितेषु प्राग्दीव्यतीयप्रकरणस्यास्य द्वितीयः पाठः अस्माकं क्रमे सम्पन्नः। नमः सर्वेभ्यः श्रोतृभ्यः।